प्रथमाध्यायः मधुकैटभवधः ॐ ऐं मार्कण्डेय उवाच सावर्णिःसूर्यतनयो यो, यो, यो मनः कथ्यतेष्टमः निशामयतदुत्पत्तिं विस्तराद्गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभोवमहाभागः सावर्णिस्तनयोरवेः स्वारोचिषेऽन्तरे पूर्वम् चैत्रवंशसमुद्भवः सुरथो नाम क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रा वौरसान् बभो शत्रवो भूपाः कोलाविध्वंसिनस्तदाम् तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि स तैर्युद्धे कोलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः समःभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्त्यदुरात्मभिः कोशो बलम् तत्रापि स्वपुरे ततः